श्री तुलसी स्तोत्रम् पापानि यानि रविसूनुपटस्थितानि गोब्रह्मबालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन गोकोटिदानसदृशं फलमाशु चषात् या दृष्टा निखिलाघसङ्घसमनी स्पृष्टा वपुः पावनी रोगाणामभिवन्दिता निरसनी सिक्तानन्तकत्राशिनी प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरोपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्येत तुलसीमूलमृत्तिकायमस्तम् नेक्षितुं शक्तः किमु दूता भयङ्कराः तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्याः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्री सखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। श्री तुलसी स्तोत्रम् पापानि यानि रविसूनुपटस्थितानि गोब्रह्मबालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन गोकोटिदानसदृशं फलमाशु चषात् या दृष्टा निखिलाघसङ्घसमनी स्पृष्टा वपुः पावनी रोगाणामभिवन्दिता निरसनी सिक्तानन्तकत्राशिनी प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरोपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्येत तुलसीमूलमृत्तिकायमस्तम् नेक्षितुं शक्तः किमु दूता भयङ्कराः तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्याः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्री सखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते
नारायण मनः प्रिये। श्री तुलसी स्तोत्रम्। पापानि यानि रविसूनुपटस्थितानि गोब्रह्मबालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन गोकोटिदानसदृशं फलमाशु चषात्। या दृष्टा निखिलाघसङ्घसमनी स्पृष्टा वपुः पावनी रोगाणामभिवन्दिता निरसनी सिक्तानन्तकत्राशिनी प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरोपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्येत तुलसीमूलमृत्तिकायमस्तम् नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्याः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्री सखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। श्री तुलसी स्तोत्रम्। पापानि यानि रविसूनुपटस्थितानि गोब्रह्मबालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन गोकोटिदानसदृशं फलमाशु चषात्। या दृष्टा निखिलाघसङ्घसमनी स्पृष्टा वपुः पावनी रोगाणामभिवन्दिता निरसनी सिक्तानन्तकत्राशिनी प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरोपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्येत तुलसीमूलमृत्तिकायमस्तम् नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्याः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्री सखी शुभे पापहारिणि पुण्यदे
नमस्ते नारदनुते नारायण मनः प्रिये। श्री तुलसी स्तोत्रम् पापानि यानि रविसूनुपटस्थितानि गोब्रह्मबालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन गोकोटिदानसदृशं फलमाशु चषात्। या दृष्टा निखिलाघसङ्घसमनी स्पृष्टा वपुः पावनी रोगाणामभिवन्दिता निरसनी सिक्तानन्तकत्राशिनी प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरोपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्येत तुलसीमूलमृत्तिकायमस्तम् नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्याः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्री सखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। श्री तुलसी स्तोत्रम् पापानि यानि रविसूनुपटस्थितानि गोब्रह्मबालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन गोकोटिदानसदृशं फलमाशु चषात्। या दृष्टा निखिलाघसङ्घसमनी स्पृष्टा वपुः पावनी रोगाणामभिवन्दिता निरसनी सिक्तानन्तकत्राशिनी प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरोपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्येत तुलसीमूलमृत्तिकायमस्तम् नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्याः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्री सखी शुभे
पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। श्री तुलसी स्तोत्रम्। पापानि यानि रविसूनुपटस्थितानि गोब्रह्मबालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन गोकोटिदानसदृशं फलमाशु चषात्। या दृष्टा निखिलाघसङ्घसमनी स्पृष्टा वपुः पावनी रोगाणामभिवन्दिता निरसनी सिक्तानन्तकत्राशिनी प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरोपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्येत तुलसीमूलमृत्तिकायमस्तं नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्याः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्री सखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। श्री तुलसी स्तोत्रम्। पापानि यानि रविसूनुपटस्थितानि गोब्रह्मबालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन गोकोटिदानसदृशं फलमाशु चषात्। या दृष्टा निखिलाघसङ्घसमनी स्पृष्टा वपुः पावनी रोगाणामभिवन्दिता निरसनी सिक्तानन्तकत्राशिनी प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरोपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्येत तुलसीमूलमृत्तिकायमस्तं नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्याः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने।
तुलसी श्री सखी शुभे पापहारिणी पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये।